कमीशमणिहं रुद्राणुवाकाञ्जवन्ध्याजन्नीप्सिद्धये श्रीभ्रमराम्बासमेतमल्लिकार्जुनस्वादेवता परब्रह्मणे नमो नमः। प्रार्थितः पूर्वकणमस्कारान् समर्पयामि। सद्योजातं प्रपद्यामीत्यावाहनं समर्पयामि। सद्योजाताय वै नमो नमः। आसनं समर्पयामि। भवे भवेनाति पादयोः पाद्यं समर्पयामि। अतिभवे भवस्वमाम् उपचारकमङ्गलस्त्राणम्। ओम आपोहिष्ठामयो भवस्तानपूज्ये दधातना महेरणाय जक्षते यो वश्यवतमोहस्तस्य भारयते हनः पृषतीर्वमातरः तस्मारङ्गमावोजस्य क्षजान्वधा आपो जनयधा जनः इति शुद्धोदकस्नानं समर्पयामि। नमस्ते रुद्रमणियव उदोद इषवे नमः। नमस्ते प्रसन्मने बाहुप्रिया उदवे नमः। या